ओम विवेक संयुतां प्रज्ञां दूरदृष्टिं तथैव च चारित्र्यं सर्वदा आदर्शं वेदमाता प्रयच्छतु सद्भविष्योज्ज्वलाकाङ्क्षा प्रभु विश्वासमेव च उच्चादर्शान् प्रति श्रद्धां तुभ्यं यच्छतु वैष्णवी श्रेष्ठकर्तव्यनिष्ठां ते प्रतिभां दृष्टमानसम् उदारात्म्यतां तुभ्यं विश्वमाता प्रयच्छतु शालीनतां च सौन्दर्यं स्नेहसौजन्यमिश्रितं ध्रुवं धैर्यं च सन्तोषं देयात् तुभ्यं सरस्वती स्वास्थ्यं मन्युमनालस्यं सोत्साहं च पराक्रमं साहसं शौर्यसम्पन्नं महाकाली प्रवर्तता वैभवं ममतां नूनं वैत्री विस्तार एव च शुचितां समतां तुभ्यं महालक्ष्मीं प्रयच्छतु ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन् मंत्रार्था सफला सन्तु पूर्णा सन्तु मनोरथा शत्रुभ्यो भयनाशोस्तु मित्राणाम् उदयस्तम् ओम दीर्घायुत्वाय बलाय वर्चसे सुप्रजास्त्वाय सहसा अथो जीवशरदः शतम् ओम आतश्चक्षुर्वेदविहितं पुरस्तात् शुक्रं चरतमपश्येम शरदः शतं जिवेम शरदः शतं शृणुयाम शरदः शतं पब्रवाम शरदः शतं धीनाशाम शरदः शतं भूयस्य शरदः शतम् ओम जीवं शरदः शतम् ओम सर्वेषां स्वस्तिं भवतु सर्वेषां शान्तिर्भवतु सर्वेषां पूर्णं भवतु सर्वेषां मङ्गलं भवतु ओम श्रीर्वर्चस्वम् आयुष्यम् आरोग्यम् आविधात् पवमानं मह्यते धान्यं धनं पशुं बहुपुण्यलाभं शतसंवत्सरं दीर्घमायुः जियो हजारों साल साल के दिन हो